विदिताखिलशास्त्रसुधा जलधे महितोपनिषत् कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिकमे शरणम् करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदं रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिकमे शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वर जीवविवेकविदं भवशङ्करदेशिकमे शरणम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भवशङ्करदेशिकमे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम् जगतीमवितुं कलिताकृतयो विचरन्ति महामहसश्चलत अहिमांशुरिवात्र विभासि गुरो भवशङ्करदेशिकमे शरणम् गुरुपुङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधी शरणागतवत्सल तत्त्वनिधे भवशङ्करदेशिकमे शरणम् विदितान मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो धृतमेव विधेहि कृपां सहजां भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम् भवशङ्करदेशिकमे शरणम्।